श्रीकृष्णाय परब्रह्मणे नमः। श्रीमन्नारायणीयं दशकं 80। सत्राजितस्त्वमथ लुब्धवदर्कलब्धं दिव्यं स्यमन्तकमणिं भगवन्नयाचीः तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयि रतां छलतो विवोढुम् अदत्तं तं तुभ्यं मणिवरमणेनाल्पमनसा प्रसेनस्तद्भ्राता गलभुवि वहन् प्रापमृगयाम् अहन्नेनं सिंहो मणिमहसि मां सभ्रमवशात् कपीन्द्रस्तं हत्वा मणिमपि च बालाय ददिवान् शशंसुः सत्राजित् गिरमनुजनास्त्वां मणिहरं जनानां पीयूषं भवति गुणिनां दोषकणिका ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरः प्रसेनं तं दृष्ट्वा हरिमपि गतो भूः कपिगुहाम् भवन्तमवितर्कयन् अतिवया स्वयं जाम्बवान् मुकुन्दशरणं हि मां कैहरोद्धुमित्यालपन् विभो रघुपते हरे जय जयेत्यलं मुष्टिभिः चिरं स्तव समर्चनं व्यधितभक्तचूडामणिः बुद्धवाततेन दत्तां नवरमणीं वरमणिं च परिगृह्णन् अनुगृह्णन् अमुमाघा सपदि च सत्राजिते मणिं प्रादाः तदनु स खलु ब्रीलालोलो विलोलविलोचनां दुहितरमहो धीमान् भामां गिरैव परार्पिताम् अदितमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्य एवादान्मणिं गहनाशयः व्रीलाकुलां रमयति त्वयि सत्यभामां कौन्तेयदाह कथयाथ कुरून् प्रयाते हि गान्धिनेयकृतवर्मगिरा निपात्य सत्राजितं शतधनुर्मणिमाजहार शोकात् कुरूनुपगतामवलोक्य कान्तां हत्वा धृतं शतधनुं समहर्षयस्तां रत्ने शशङ्क इव मैथिलगेहमेत्य रामो गदां समशिशिक्ष तथार्तराष्ट्रम् अक्रूर एष भगवन् भवदिच्छयैव सत्राजितः कुचरितस्य युयोज हिंसाम् अक्रूरतो मणिमना हृतवान् पुनस्त्वं तस्यैव भूतिमुपधातुमिति ब्रुवन्ति भक्तस्त्वयि स्थिरतरः स हि गान्धिनेयः तस्यैव कापथमतिः कथमीश जाता विज्ञानवान् प्रशमवानहमित्युदीर्णं गर्वं ध्रुवं शमयितुं भवता कृतैव यातं भयेन कृतवर्मयुतं पुनस्तम् आहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे विनिधाय तुष्यन् भामाकुचान्तशयनः पवनेशपायाः श्रीकृष्णाय परब्रह्मणे नमः।